श्री गुरुभ्यो नमः। राजकुमार जी, मम ध्वनिः तत्र गच्छति खलु? मन्येऽहं गच्छति। एवं, धन्यवादः। श्री गुरुभ्यो नमः। वाक्यकारं वररुचिं भाष्यकारं पतंजलिं पाणिनिं सूत्रकारं च प्रणतोस्मि मुनित्रयम्। ओम नमः पाणिनि कात्यायन पतंजलिभ्यः शब्दविद्या संप्रदाय कर्तृभ्यो महद्भ्यो गुरुभ्यः। महदिदं प्रमोदस्थानं यदत्र परमगुरूणां तत्र भवतां परमसम्माननीयानां राम मनोहर मिश्र महाभागानां स्मृतौ इयं व्याख्यानमाला अस्माकं परमपूज्यानां वैयाकरण तल्लजानां प्रोफेसर रमाकांत पांडेय महाभागानां अध्वदर्शे इयं परमगुरूणां स्मृतिव्याख्यानमाला आयोज्यते। तत्र गुरूणां परमगुरूणां सकाशे अध्येतुं मयः अवसरः लब्धः इति विज्ञाय आत्मानम् अहं धन्यं मन्ये। यदा काशी हिंदू विश्वविद्यालये गुरूणां मार्गदर्शकत्वे अहं शोधकार्यं कुर्वन् अभूवम्, तदा तेषां समीपे संपूर्णानंद संस्कृत विश्वविद्यालये व्युत्पत्तिवादस्य शाब्दबोधे चैकपदार्थे अपरपदार्थस्य संसर्गः संसर्गमर्यादया भाषते इति पंक्ति तेभ्यः अधीता। कानिचित् दिनान्येव अहं तेषां समीपे अध्येतुम् अगच्छम्। अनन्तरं मम अन्यत्र नियुक्तिः अभूत् इति कृत्वा तत्र पौनःपुन्येन अध्येतुम् अवसरं न लब्धवान् इति खेदस्य अयं विषयः। तथापि तेषां सान्निध्यं मया प्राप्तम् इति स्मारं स्मारं नितान्तं प्रसीदामि। तत्रापि तेषां शिष्याणां मम पूज्य गुरूणां कृपया अद्य अहं तेषां स्मृतौ भूति पदार्थ विमर्शः इति गुरुभिः विषयः तत्र निर्धारितः अस्ति। अत्र कः विषयः मया उच्यते इति चेत् आदिमा या परिभाषा सा एव परिभाषा अत्र मया उपस्थाप्यते। तर्हि तस्याः परिभाषायाः कः अभिप्रायः, किमर्थं सा परिभाषा परिभाषेन्दुशेखरस्य आद्ये प्रकरणे आद्यत्वेन उपन्यस्ता। परिभाषा पदार्थे परिभाषात्वं किम् इति सर्वमपि भूतिटीकायां प्रपञ्चितमस्ति। तर्हि परिभाषेन्दुशेखरे ग्रन्थे परिभाषा पदस्य प्रविष्टत्वाद् तत्र परिभाषा पदार्थः कः इत्यस्माभिः अवश्यं ज्ञेयम्। अतः भूतिटीकायां तात्याशास्त्री लिखति संकेत ग्राहक भिन्नत्वे सति शब्द धर्मिक साधुत्व प्रकारक
शास्त्रजन्य अप्रामाण्य ज्ञानानास्कंदित बोधे सहकारित्वेन मुन्यभिप्रेतत्वे सति पाणिन्नुच्चरित भिन्नत्वं परिभाषात्वं। इत्थं भूता परिभाषा अत्र परिभाषेन्दुशेखरे निरूपिताः सन्ति। इदं यल्लक्षणं भूतिटीकायां परिभाषायाः उपस्थापितं तस्य समन्वयः अपि अस्माभिः कर्तुं शक्यते। संकेतग्राहक भिन्नत्वे सति इति सत्यन्तस्य दलस्य लक्षणे प्रविष्टत्वात् संज्ञासूत्राणां व्यावृत्तिः। यतो हि व्यावृत्ति व्यवहारो वा लक्षणस्य प्रयोजनं, तर्हि एतादृश परिभाषायाः लक्षणकरणेन कस्य व्यावृत्तिर्भवति, कुत्र इदं लक्षणं गच्छति इति अस्माभिः अवश्यं वेदितव्यम्। तर्हि संकेतग्राहक भिन्नत्वे सति संज्ञासूत्राणि सकलान्यपि संकेतग्राहकानि भवन्ति। यतो हि वृद्धिरादैच् अदेङ्गुणः इत्यादिभिः सूत्रैः कश्चन संकेतः प्रतिपाद्यते। वृद्धिरादैच् इत्यस्मिन् सूत्रे वृद्धि इति पदम् आदैच् रूपे अर्थे शक्तम्, अर्थात् वृद्धिपदस्य संकेतः आदैच् रूपे अर्थे अस्ति। गुणपदस्य संकेतः आदेङ् रूपे अर्थे अस्ति। एवं च किमागतं, संज्ञासूत्राणां संकेतबोधकता सुस्थिरा। तर्हि संज्ञासूत्राणाम् अत्र परिभाषात्वेन ग्रहणं मा भूत्, अतएव तत्र लक्षणे संकेतग्राहक भिन्नत्वं प्रतिपादितं। तदग्रे संकेतग्राहक भिन्नत्वे सति शब्दधर्मिक साधुत्व प्रकारक शास्त्रजन्य अप्रामाण्य ज्ञानानास्कंदित बोधोपयोगी बोधजनकत्वं परिभाषाणाम् अस्ति। इदानीं तत्र अष्टाध्याय्यां यावन्ति सूत्राणि सन्ति, तैः सूत्रैः कस्यचित् लक्ष्यस्य सिद्धिः अस्माभिः विधीयते। यथा इको यणचि इत्यनेन शास्त्रेण शुद्ध्युपास्यः इत्यस्य सिद्धिः अस्माभिः विधीयते। तर्हि तत्र इदं विवेचनीयमस्ति, तेन सूत्रेण लक्ष्यधर्मिक साधुत्व प्रकारक अप्रामाण्य ज्ञानानास्कंदित बोधोपयोगी बोधजनकत्वम् उपस्थाप्यते न वा। शुद्ध्युपास्यः इत्याकारकः प्रयोगः साधु इति यज्ञानमस्ति, तद्ज्ञानम् इको यणचि इति सूत्रेण बोधनीयम्। किन्तु तादृशं ज्ञानम् इको यणचि इति शास्त्रेण प्रतिपादयितुम् अशक्यम्। यतो हि अचि सति इकः स्थाने यण् भवति, एवं सति अर्थे क्रियमाणे पूर्वस्य इकः परस्य इकः व्यवहितस्य अव्यवहितस्य च इकः यणापत्तिः जायेत। तस्मात् तस्मिन् सूत्रे शब्द धर्मिक साधुत्व प्रकारक बोधः इदानीं नास्ति। तर्हि तादृशस्य बोधस्य नाम अप्रामाण्य ज्ञानानास्कंदित, अप्रामाण्य रूपं यद् ज्ञानं तादृशस्य ज्ञानस्य अनास्कंदितत्वम् अनाक्रान्तत्वं यदा भविष्यति तदानीमेव तत्र शब्द धर्मिक साधुत्व प्रकारक अप्रामाण्य ज्ञानानास्कंदित बोधजनकम् इको यणचि इति सूत्रं भविष्यति। किन्तु तादृशः बोधः तेन सूत्रेण न जायते। कुतः न जायते? यतो हि तत्र तस्य सूत्रस्य अर्थनिर्णयः एतावता न जातः।
अतः किं करणीयं भवति तत्र शब्दधर्मिक साधुत्व प्रकारक अप्रामाण्य ज्ञानानां स्कन्दित बोधाय तस्मिन्निति निर्दिष्टे इति परिभाषायाः तत्र उपस्थापनम् अस्माभिः विधीयते। तत्परिभाषा बलात् कः तत्र अर्थः नाम सप्तम्यन्त पद घटित बोधे सप्तम्यन्त पद घटक सूत्रे अव्यवहितस्य पूर्वस्य इति अंशस्य द्वयस्य उपस्थितिः भवति। अधिकरण पद घटित सूत्रे एव तस्याः परिभाषायाः उपस्थितिः भवति। पद उपस्थापक पक्षे तत्र अव्यवहितस्य पूर्वस्य यदा उपस्थितिः भवति तदानीम् अजव्यवहितस्य पूर्वत्व विशिष्टस्य इकस्थाने यन् भवति इत्यर्थः यदा जायते तदानीं तस्मिन् सूत्रे शास्त्रत्वम् आयाति। तदानीमेव शुद्ध्युपास्यः इत्ययं प्रयोगः साधु इति कथने इति प्रतिपादने तस्य सूत्रस्य शास्त्रत्वं प्रामाण्यत्वं वा जायते नान्यथा। तर्हि एवं च अस्माभिः इदानीं पाणिनि उच्चरित परिभाषा विषये इदानीं समन्वयः विहितः, किन्तु अस्मिन् ग्रन्थे याः परिभाषाः सन्ति तत्र समन्वयः अपि अपेक्षितः अस्ति। यतोहि एताभिः परिभाषाभिः शास्त्रेषु शास्त्रत्वं व्यवस्थाप्यते। प्रथमस्य प्रकरणस्य नाम अस्ति शास्त्रसम्पादकत्व प्रकरणम्। ततः परम् अस्मिन् ग्रन्थे द्वितीयं प्रकरणं भवति बाधबीज प्रकरणम्, तृतीयं प्रकरणं भवति शास्त्रशेष प्रकरणम्। एवं च आहत्य अस्मिन् ग्रन्थे प्रकरणत्रयं विद्यते। तर्हि किमर्थम् अत्र ग्रन्थे शास्त्रसम्पादकत्व रूप प्रकरणस्यैव प्राथम्येन उपदेशः, कुतो न बाधबीज प्रकरणस्य प्राथम्येन उपदेशः जायताम् इत्यपि काचित् शङ्का अत्र भवितुम् अर्हति। तर्हि तत्र एवम् उच्यते भूतिटीकायां शास्त्रत्व संपत्तिम अंतरा नाम शास्त्र संपादकत्वम अनंतरा बाध बीज कथनं भवितुम नार्हति। बाध्य बाधक भावः तदा एव भवितुम अर्हति यदा शास्त्रत्वम आयाति। यतोहि सूत्राणां बाध्य बाधक भावः न भवति, अपितु सूत्रजन्यः यः अर्थः तदर्थस्यैव बाध्य बाधक भावः भवति इति सिद्धान्तः। तर्हि यदि बाध्य बाधक सूत्रजन्यः अर्थः एव न भविष्यति तदानीं तत्र बाध्य बाधक भावः अस्माभिः कल्पयितुम् अशक्यः। तर्हि तेषु बाध्य बाधक सूत्रेषु आदौ शास्त्रत्वम् अस्माभिः आनेयम्। तर्हि शास्त्रत्वं कथम् आगमिष्यति? यदा शास्त्र संपादकत्वस्य आदौ प्रतिपादनं भविष्यति। यतोहि सूत्रेषु शास्त्रत्वम् एताभिः परिभाषाभिः एव आयाति, नान्यथा। कथम् आयाति? तर्हि शास्त्रत्वं नाम किम्? सूत्रं शास्त्रं, किन्तु शास्त्रे शास्त्रत्वं कदा आगच्छति? यदा एताभिः परिभाषाभिः तत्र सहयोगः क्रियते तदानीमेव, नान्यथा। तर्हि एताभिः परिभाषाभिः कथं विधिसूत्राणां सहयोगः क्रियते इत्यत्र उच्यते। शास्त्रे शास्त्रत्वं नाम अप्रामाण्य ज्ञानानां स्कन्दित बोधजनकत्वम् एव। तर्हि अप्रामाण्य ज्ञानानां स्कन्दितः बोधः परिभाषां ऋते परिभाषायाः ऋते भवितुं नार्हति।
कथम इति चेत् इदानीं जराया जरसंज्ञतरस्याम् इति शास्त्रम् अस्ति, किन्तु एतेन शास्त्रेण निर्जर शब्दस्य स्थाने जरस् आदेशः कर्तुं न शक्यते। कुतः? सूत्रे जरा इति शब्दः, लक्ष्ये निर्जर इति शब्दः, एवं च निर्जर शब्दस्य स्थाने जरा आदेशः तत्सूत्रेण कर्तुं न शक्यते। तर्हि तस्मिन् सूत्रे शास्त्रत्वं न आयाति। शास्त्रत्वं नाम शब्द धर्मिक साधुत्व प्रकारक अप्रामाण्य ज्ञानानास्कन्दितत्वमेव। तर्हि निरजरसौ इत्ययं प्रयोगः साधु इति वक्तुमेव न शक्नोति। कुतः? तादृशकथने तस्य सूत्रस्य शक्तिरेव नास्ति, सामर्थ्यमेव नास्ति। तर्हि तत्र शास्त्रत्वाभावे तादृशं सामर्थ्यं नास्ति। तर्हि कथं तत्र तादृशस्य सामर्थ्यस्य आनयनं भविष्यति? तदा निर्दिश्यमानस्यादेशा भवन्ति इति परिभाषया एव तस्मिन् सूत्रे शास्त्रत्वम् आनीयते। तत् परिभाषया एव निर्दिश्यमानस्यादेशा भवन्ति इति परिभाषया एव तत्र शास्त्रत्वम् आनीयते। एवञ्च किमागतम्? एवमेव नेरगदनदपद इत्यस्यापि शास्त्रस्य शास्त्रत्वम् अप्रामाण्य ज्ञानानास्कन्दित बोधजनकत्वं यदागमास्तद्गुणीभूतास् तद्ग्रहणेन गृह्यन्ते इति परिभाषायाः ऋते अप्रामाण्य ज्ञानानास्कन्दित बोधः नेरगदनद इति सूत्रस्य न जायते। कुतः? प्रणिदापयति इत्ययं प्रयोगः साधु इत्याकारक शब्द धर्मिक साधुत्व प्रकारक अप्रामाण्य ज्ञानानास्कन्दित बोधोपयोगी बोधः परिभाषायाः नाम यदागमास्तद्गुणीभूतास्तद्ग्रहणेन गृह्यन्ते इत्यस्याः परिभाषायाः ऋते भवितुं नार्हति। तर्हि एतावता किमागतं? परिभाषायाः लक्षणमागतं संकेत ग्राहक भिन्नत्वे सति शब्द धर्मिक साधुत्व प्रकारक शास्त्रजन्य अप्रामाण्य ज्ञानानास्कन्दित बोधकत्वे सति मुन्यभिप्रेतत्वे सति पाणिन्युच्चरित भिन्नत्वम् एव अत्र ग्रन्थे परिभाषा सन्ति। पाणिन्युच्चरित भिन्नत्वम् इति दलस्य लक्षणे दानेन पाणिन्युच्चरितानां तस्मिन्निति निर्दिष्टे पूर्वस्य तस्माद्युत्तरस्य इत्यादीनां परिभाषाणाम् अत्र संग्रहः नास्ति। मा भूत् एतदर्थं तत्र पाणिनि उच्चरित भिन्नत्वं लक्षणे उपपादितमस्ति। अस्तु, इदानीम् अग्रे गच्छामः। परिभाषायाः स्वरूपम् अस्माकं पुरतः इदानीम् आगतमस्ति। तर्हि शास्त्रसम्पादकत्वे अपि प्रकरणे या प्रथमा परिभाषा अस्ति सा परिभाषा भवति व्याख्यानतो विशेष प्रतिपत्तिः नहि संदेहादलक्षणम् इति। परिभाषेन्दुशेखरे शास्त्र संपादकत्व रूप आद्ये प्रकरणे इयं या परिभाषा आद्यत्वेन ग्रंथकारः श्रीमान् भट्टोजी दीक्षितः अपि पठत तत्र किं कारणम्? कुतो न अन्या काचित् परिभाषा आद्यत्वेन पठितुं शक्या? यथोद्देश्यं संज्ञा परिभाषं कार्यकालं संज्ञा परिभाषम् इत्थं भूताः अनन्ताः परिभाषाः सन्ति। प्रथमे तन्त्रे व्याख्यानतो इत्यारभ्य एकदेश विकृतम् अनन्यवत् इत्यान्तं परिभाषा पठिताः सन्ति। तर्हि तासु परिभाषासु आद्या इयं परिभाषा किमर्थं ग्रन्थकृता उपात्ता
इति तत्र प्रश्नः जायते। किन्तु ततः प्राक् एतस्यैव प्रकरणस्य आरम्भः किमर्थम् इत्यपि प्रश्नः अस्ति। तस्य उत्तरं दत्तं पुनरपि उच्यते। नाम शास्त्रसम्पादकत्वरूपप्रकरणस्यैव कुतः आदौ ग्रन्थे आरम्भः। तर्हि तत्र ग्रन्थकारः कथयति बाधबीजप्रकरणस्य आदौ उपादानं कर्तुम् अशक्यम्। कुतः? शास्त्रत्वे सत्येव बाध्यबाधकभावः भविष्यति। यदा शास्त्रे शास्त्रत्वम् आगमिष्यति ततः परम् एव बाध्यबाधकभावः भवति। तर्हि बाध्यबाधकभावस्य प्राक् शास्त्रत्वं तस्मिन् सूत्रे अवश्यं साधनीयं। तर्हि तत्साधनार्थं शास्त्रसम्पादकत्वप्रकरणम् एव आदौ उपादेयत्वेन आरब्धुं शक्यते, नान्यथा। तर्हि एतावता शास्त्रत्वं सम्पादयितुम् एतस्य प्रकरणस्य आरम्भः। अतएव तत्र भूतटीकाकारः कथयति पूर्वोक्तप्रकरणद्वया विशिष्टानाम् अर्थानां बोधकत्वाद् अन्ते, नाम प्रकरणद्वयात् परम् अन्ते शास्त्रशेषप्रकरणस्य आरम्भः अस्ति। तत्र शास्त्रशेषप्रकरणे प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इति परिभाषाम् आरभ्य अर्धमात्रा लाघवेन पुत्रोत्सवं मन्यन्ते वैयाकरणः इत्यान्तं तृतीयं प्रकरणम् अस्ति। तर्हि तस्य तृतीयस्य प्रकरणस्य एतयोः द्वयोः प्रकरणयोः अनन्तरम् एव भवितुमर्हति। अतएव निरूपणार्हं शास्त्रशेषनामकं तृतीयं प्रकरणं सन्दर्भशुद्धिम् अनुरुध्य क्रमेण ग्रन्थकारः नागेशः उपनिबबन्ध इति लिट् लकारे प्रथमपुरुषे एकवचने प्रयोगः उपनिबबन्ध इति टीकाकाराणां तत्र प्रयोगवैशिष्ट्यमस्ति। उपनिबबन्ध किम्? उपनिबबन्ध शास्त्रसम्पादकत्वरूपं यत् प्रकरणमस्ति तदेव प्रकरणं ग्रन्थस्य आदौ उपनिबबन्ध उपनिबद्धवान् इत्यर्थः इत्यागतम्। तर्हि अत्र या परिभाषा अस्ति सा भवति व्याख्यानतो विशेषप्रतिपत्तिः न हि सन्देहादलक्षणम् इति। तर्हि इयं खलु परिभाषा या अस्ति तस्याः परिभाषायाः का वा आवश्यकता? किमर्थम् इयं परिभाषा अत्र इदानीम् आरब्धा? तर्हि तस्य परिभाषारूपस्य अवतरणं श्रीमान् नागोजी भट्टः ददाति। ननु लण अय्युण सूत्रयोः णकारद्वयस्यैव उपादानेन अण इण ग्रहणेषु संदेहाद् अनिर्णयः अत आह व्याख्यानतो विशेष प्रतिपत्तिः न हि संदेहादलक्षणम् इति। इदानीं यः प्रश्नः उत्थापितः किमर्थम् इयं परिभाषा आदौ तदुच्यते, ततः परम् अवतरणविषये व्याख्यायते। इयं परिभाषा आद्यत्वेन किमर्थं? तर्हि भूतिटीकाकारः तत्र कारणद्वयं प्रतिपादयति। अस्याः परिभाषायाः आद्यत्वेन उपादाने हेतुद्वयं वदति। सर्वशास्त्र उपकारकत्वेन इति एकः हेतुः। इयं या परिभाषा सा परिभाषा सर्वशास्त्र उपकारिका। कथम् इयं परिभाषा सर्वशास्त्र उपकारिका इति चेत् अन्याः याः परिभाषाः तासां परिभाषाणां कश्चन एकदेशः भवति। यथा सप्तम्यन्तपदघटितसूत्रेषु तस्मिन्निति निर्दिष्टे परिभाषा उपतिष्ठते। निर्दिश्यमानस्यादेशाः भवन्ति इति परिभाषायाः कश्चन देशविशेषः। यदागमास्तद्गुणीभूता परिभाषा तत्रैव प्रवर्तिष्यते यत्र आगमो भविष्यति। एवं च कार्यकाल परिभाषा
यथोद्देशं कार्यकालं नाम कार्यकाल विशिष्टाया कार्यकाल बोधिका परिभाषा यथोद्देश बोधिका परिभाषा तासां परिभाषाणामपि तत्र तत्र स्थानत्वं निर्दिष्टमस्ति। किन्तु इयं या परिभाषा अस्ति सा परिभाषा सर्वत्रापि शास्त्रे यत्र यत्र संदेहः भवति तत्र तत्र इयं परिभाषा उपतिष्ठते, नाम प्रामाण्यत्वेन उपतिष्ठते, प्रामाण्यम् उपपादयति इत्यर्थः। तर्हि सर्वशास्त्र उपकारकत्वेन इति एकः हेतुः, अन्यः अपि हेतुः तत्र श्रीमता भूतिटीकाकारेण उपपादितः। सः कः तर्हि कथयति, भगवान् शङ्करः वर्णसमाम्नाय सूत्रेषु अनुबन्धम् उपदिदेश, नाम भगवान् शङ्करः एव एषु 14 सूत्रेषु अनुबन्धम् उपदिदेश। अतः इयं खलु या परिभाषा सा परिभाषा अनुबन्धेन ज्ञापिता इति कृत्वा तस्याः परिभाषायाः पूज्यत्वेन आदौ उपन्यासम् अर्हति। नाम इयं या परिभाषा अन्या या परिभाषाः ताः सर्वाः परिभाषाः सूत्रेण ज्ञापिताः। सूत्रकार अपेक्षया शिवस्य भगवतः प्राबल्यमस्ति, अतः साक्षात् शिव प्रणीत अनुबंध ज्ञापितत्वात् अस्याः अभ्यर्हितत्वात् इयं परिभाषा आद्यत्वेन उपन्यस्ता। तर्हि किमागतम् एतावता? हेतुद्वयमागतम्। अस्याः परिभाषायाः सर्वासां परिभाषाणाम् अपेक्षया अभ्यर्थितत्वमस्ति, पूज्यत्वमस्ति। तस्मात् पूज्यत्वात् आदौ अभिनिवेशा अस्याः परिभाषाया। लोकेपि अस्माभिः दृश्यते यः अभ्यर्थितः भवति, यः पूज्यः भवति, तस्यैव अस्माभिः आदौ तत्र पूजा विधीयते, अनन्तरम् इतरेषां। तथा प्रकृतेपि अस्याः परिभाषायाः भगवान् शिव प्रणीत अनुबन्धत्वेन ज्ञापितत्वात् अभ्यर्थितत्वात् किंच सर्वशास्त्र उपकारकत्वात् आदौ अस्याः उपादानं। तदेव टीकायां लिख्यते, तात्पर्य निर्णायक प्रमाण निरूपणात् सर्वशास्त्र उपकारकत्वेन वर्ण समाम्नायस्थ महेश्वर प्रणीत णकार अनुबंध ज्ञापितत्वेन च अभ्यर्थितत्वात् प्रथमम् उपन्यासम् अर्हन्तीं परिभाषां व्याचिख्यासुः व्याख्यातुम् इच्छुकः इति व्याचिख्यासुः तत्र भवान् नागेश भट्टः अवतारयति। अत्र किमागतम्? अभ्यर्थितत्वाद् एव इयं परिभाषा आदौ उपस्थापिता। तर्हि अस्याः परिभाषायाः तत्र अवतरणं कथमस्ति? तर्हि उच्यते, ननु इति यः निपातः स च निपातः प्रश्नार्थे भवति। इयं खलु शास्त्रकाराणां शैली। न च इति पदेन ननु इति पदेन च प्रश्नः कश्चन उपस्थाप्यते, यत्र संशयः भवति तादृशस्य विषयस्य ननु इत्यनेन उपस्थापनं जायते। तर्हि ननु लण अय्युण सूत्रयोः लण च अय्युण च इति लण अय्युणौ तौ सूत्रौ इति लण औ अय्युण सूत्रौ तयोः लण अय्युण सूत्रयोः नाम लण सूत्रे अय्युण सूत्रे च इत्यर्थः। तर्हि लण अय्युण सूत्रयोः किमस्ति? णकारद्वयस्यैव उपादानेन। इदानीं पश्यन्तु अत्र कथं द्वन्द्वः भविष्यति। यतोहि ज्ञातपदार्थानाम् एव द्वन्द्वः भवति इति मनोरमायाम् अस्माभिः अन्योन्याश्रयस्य
दोषस्य निरूपणावसरे अथवा परिहारावसरे अस्माभिः ज्ञातमस्ति यत् ज्ञातपदार्थानाम् एव सर्वत्र द्वन्द्वसमासः भवति। इदानीं प्रकृते लण् अय्युण् इत्यनयोः द्वन्द्वः कृतः अस्ति, किन्तु अग्रे ग्रन्थकृता उच्यते णकारद्वयस्यैव उपादानेन। कुत्र अस्ति णकारद्वयस्य उपादानम्? इदानीं कीदृशः अर्थः आयाति? यदि अय्युणसूत्रे णकारद्वयस्य उपादानं लणसूत्रे वा णकारद्वयस्य उपादानं तदानीं णकारद्वयविशिष्टस्य अण् इत्यस्य णकारद्वयविशिष्टस्य अय्युण् इत्यस्य ज्ञातत्वेन नाम तादृश अर्थबोधजनकत्वेन एतयोः द्वयोः द्वन्द्वः भवितुमर्हति। किन्तु इदानीम् उभयोः सूत्रयोः प्रत्येकं णकारद्वयस्य उपादानं नास्ति, तस्मात् णकारद्वयत्वावच्छिन्नेन अण्पदस्य अय्युणपदस्य च ज्ञानाभावात् तत्र द्वन्द्वा अनुपपत्तिः इति कश्चन संशयः कृतः। तस्य संशयस्य निराकरणं भूतिटीकाकारेण एवं कृतं। णपदम विद्यमानणकारपरं तेन उक्तसूत्रयोः विद्यमानौ यौ णकारौ तद्वयस्य इत्यर्थः। नाम प्रत्येकसूत्रेण णद्वय अभावेन या शंका कृता सा शंका अत्र अस्माभिः स्वीकर्तुं न शक्या। कुतः? णपदं यत् तत्र अवतरणे आगतं तत्र णपदं विद्यमानणकारपरं तेन प्रत्येकं सूत्रे एकैकस्य णकारस्य उपादाने सत्यपि तत्र एकणकारत्वेन ज्ञातपदार्थयोः द्वयोः द्वन्द्वः भवितुम् अर्हत्येव न काचित् अनुपपत्तिः। तर्हि तदेव लिखति एतेन प्रत्येकसूत्रे णद्वयाभावेन द्वन्द्वानुपपत्तिः इति यत् पूर्वपक्षिणा आक्षेपः कृतः स च आक्षेपः इदानीं परास्तः अपास्तः इति। तर्हि लण् अय्युण् सूत्रयोः णकारद्वयस्य नाम लणसूत्रे एकः णकारः अय्युण् सूत्रे अपरः णकारः एतद्द्वयस्य णकारस्य उपादानेन अण् इण् ग्रहेणेषु संदेहाद् अनिर्णयः। अण् इण् ग्रहेणेषु अण् च इण् च इति अण् इणौ तयोः ग्रहणम् अण् इण् ग्रहणं तेषु अण् इण् ग्रहेणेषु अत्र ग्रहणं भावे ल्युडन्तं तस्मात् अण् इणोः ग्रहणम् अण् इण् ग्रहणं नाम अण् ग्रहणम् अण् बोधक प्रत्याहारे इत्यर्थः। अण् पद घटित सूत्रे इत्यप्यर्थः। यदा ग्रहण इति पदार्थः अधिकरण ल्युडन्तः तदानीम् अण् गृह्यते अस्मिन् तत् अण् ग्रहणं तेषु अण् इण् ग्रहेणेषु सूत्रेषु इत्यर्थः। नाम अण् पद घटित सूत्रेषु इण् पद घटित सूत्रेषु संदेहाः। कथम तत्र संदेहः? कथम संदेहः? अण् पद घटित सूत्रे कथम संदेहः? संदेहाद् अनिर्णयः इति अवतरणे लिखति। इदानीं पश्यन्तु संदेहः कुत्र भवति? संदेहः एकस्मिन् धर्मणि कोटिद्वय अवगाहि ज्ञानं यदा भवति तदानीम् एव संदेहः जायते। यथा स्थाणुर्वा पुरुषो वा इत्येकस्मिन्नेव धर्मणि पुरुषत्वेन स्थाणुत्वेन वा अवगाहनं जायते इति कृत्वा तत्र संदेहः भवति। तर्हि प्रकृते
अयुण सूत्रे नाम अणुदित सवर्णस्य चा प्रत्ययः इदमेव सूत्रम् अणपद घटितं सूत्रम् इणो इणः सः इत्यपि सूत्रम् इणपद घटितं सूत्रम् तर्हि तत्र सूत्रे संदेहः कथं संदेहः संदेहस्तु तत्रैव भवति यत्र अनेकार्थानाम् उपस्थितिः भवति तर्हि अणपदार्थे अणपदस्य कुत्र शक्तिः इत्यस्माभिः ज्ञेयं नाम अणपदस्य अकारादि समुदाय घटक वर्ण बोध्यत्वावच्छिन्ने शक्तिः इणपदस्य इकारादि समुदाय घटक वर्ण बोध्यत्वावच्छिन्ने शक्तिः इत्यस्ति इति शक्तिः तत्र एका एव अस्ति तस्मात् कीदृशः संदेहः तदा उच्यते तात्पर्य संदेहः संदेहः अत्र तात्पर्य संदेहः किं भगवान् पाणिनिः अणुदित सवर्णस्य चा प्रत्ययः इति सूत्र घटके अणपदे वर्णत्रय बोध तात्पर्येण अणपदम उदचीचरत् अथवा वर्ण चतुर्दश बोध तात्पर्येण अणपदम उदचीचरत् इति तत्र तात्पर्यं न ज्ञायते अतः तात्पर्य संदेहः तत्र अस्ति एवमेव इण प्रत्याहार घटित सूत्रेष्वपि इण इति पदम इकारादि णान्त समुदाय घटकत्वावच्छिन्ने शक्तम इति सत्यम किंतु तत्र वर्णद्वय बोध तात्पर्येण भगवान् पाणिनिः इण इति पदम उदचीचरत् अथवा वर्णत्रयोदश बोध तात्पर्येण इण इति पदम उदचीचरत् इति तात्पर्यं वक्तुः न ज्ञायते तस्मात् तात्पर्य संदेहः अत्र अस्ति तात्पर्य संदेहादेव अनिर्णयः अनिर्णयः इत्यस्य कः अभिप्रायः अनिर्णयः इत्यस्य शाब्दबोधः अभावः शाब्दबोधाभावः यतो हि शाब्दबोधे तात्पर्यस्यापि कारणता अभ्युपगता अस्ति एवं च किमागतम् एतावता शाब्दबोधे तात्पर्यस्य कारणत्वात् कारणस्य अभावे कार्यं न भवति यतो हि कार्योत्पत्तौ यत्किंचित् कारणं कारणं भवति तर्हि प्रकृते शाब्दबोध रूप कार्यं प्रति तात्पर्य ज्ञानं कारणं भवति तात्पर्य ज्ञानाभावे तावत् शाब्दबोधाभावः इत्येका पक्षः नाम शाब्दबोधे तात्पर्यस्य कारणत्वम् अस्ति न वा इत्यत्र विदुषां मतभेदः अस्ति भट्टनागेशस्य मते तत्र तात्पर्यस्य शाब्दबोधे हेतुता तिरस्कृता अस्ति अतएव नागेश गूढ़ार्थ प्रकाशिकायां तत्र पेर सूर्यनारायण शास्त्री महाभागैः नागेश भट्टस्य मतम् उपस्थापितं तत्र उक्तं ये तु तात्पर्य संदेहात् शाब्दबोधाभावः इति प्रतिपादयन्ति वाराणसेयाः तन्न नाम क्वचित् कैश्चित् तात्पर्यस्य शाब्दबोधे हेतुता प्रतिपादिता अतः सच हेतुता नागेश भट्टेन अन्यत्र तिरस्कृता तस्मात् अत्र प्रकृते अयं ग्रन्थः भट्टनागेशस्य अस्ति इति कृत्वा अत्र तात्पर्याभावे शाब्दबोधः न भवति इति न शाब्दबोधस्तु जायते किन्तु कीदृशः शाब्दबोधः तर्हि संदेहात्मकः शाब्दबोधः इत्युच्यते एवं च शाब्दबोधः न जायते इति न तात्पर्य संदेहात् संदेहात्मकः शाब्दबोधः जायेत संदेहात्मक शाब्दबोधात् निर्णयात्मक शाब्दबोधः न जायेत
अतः किं कर्तव्यं? किमागतम् एतावता? तदेव अत्र लिख्यते। तात्पर्य संदेहात् शाब्दबोधः एव न इति मते, इति कस्यचित् मतमस्ति। शाब्दबोधाभावः, तात्पर्य संदेहात् संदेहात्मकः शाब्दबोधः इति मते निर्णयात्मक शाब्दबोधाभावः इत्येव अत्र पक्षः नागेशस्य अभिमतः। एवं च तात्पर्य संदेहात् संदेहात्मकः शाब्दबोधः स्यात्, संदेहात्मकात् शाब्दबोधात् निश्चयात्मकः शाब्दबोधः न जायेत इति तत्र संदेहस्य अवश्यं निराकरणीयत्वम् आपदति। तर्हि अण इण ग्रहणेषु णकारद्वयस्यैव उपादानेन अण इण ग्रहणेषु संदेहः जायते। किं भगवान् पाणिनिः अण इति पदं वर्णत्रयबोधतात्पर्येण उच्चारितवान्, आहोस्वित् वर्णचतुर्दशबोधतात्पर्येण उच्चारितवान् इति तत्र संशयः जायते। तदग्रे इदानीं परिभाषायाः व्याख्यानात् प्राग् अत्र कश्चन मध्ये आक्षिपति। भवन्तः ध्यानेन शृण्वन्तु। इदानीम् अस्माभिः किं ज्ञातम् एतावता? तात्पर्य संदेहे निर्णयजनक शाब्दबोधः न भवति, किन्तु विचार्यताम्। अणुदित सवर्णस्य चा प्रत्ययः इत्यस्मिन् सूत्रे अणपदेन कीदृशः बोधः भवति? इणपदेन वा कीदृशः बोधः भवति? अथवा अणपदस्य कुत्र संकेतः, इणपदस्य कुत्र संकेतः इति विचारणीयम्। ततः प्राक् इदमपि विचारणीयं, यत्र संदेहः कुत्र भवति, संदेहः कुत्र भवति। तर्हि भूतिटीकायाः अपि काचित् टीका अस्ति, तत्त्वप्रकाशिका। तर्हि तत्त्वप्रकाशिकायाम् उच्यते संदेहः कुत्र भवति, नाम यत्र शक्यतावच्छेदक भेदः भवति। शक्यतावच्छेदका भेदे शक्यतावच्छेदकस्य भेदे सति संकेत भेदः भवति। संकेत भेदे सत्येव तात्पर्य संदेहः, नाम तदा एव संदेहः भवति यदा संकेत भेदः तदा एव यदा शक्यतावच्छेदक भेदः। इदानीम् अत्र पश्यन्तु, अण् इति कथनेन संकेत भेदः नास्ति। संकेत भेदाभावे शक्यतावच्छेदक भेदोऽपि नास्ति। इदानीम् अत्र एवं वक्तुं शक्यते, चिन्ता मास्तु, अत्र क्लेशः नास्ति, उच्यते। वयं जानीमहे अनेकार्थ स्थले खलु तत्र संदेहः भवति। ये शब्दाः अनेकार्थकाः भवन्ति तत्र संदेहः जायते। यथा हरिशब्दः नानार्थकः, तत्र हरि शब्द उच्चारण प्रसंगे श्रोत्रा न ज्ञायते यत् वक्त्रा केन तात्पर्येण इदं पदम् उच्चारितम्, यतो हि तस्य अनेके अर्थाः। तर्हि नानाधर्मावच्छिन्न शक्तिनिरूपकतावच्छेदकैकधर्मवत्वं यत्र भवति तत्र संदेहः अवश्यं भवति। यथा एकम् उदाहरणं स्वीकुर्मः, सैन्धवम् आनय। इदानीं सैन्धव पदस्य संकेतः लवणे अस्ति एवं च अश्वे अस्ति। अवगतं? नाम सैन्धव पदस्य शक्तिः लवणे अस्ति, अश्वे च अस्ति। तर्हि तत्र सैन्धवम् आनय इति कथनेन श्रोत्रा न ज्ञायते यत् वक्तुः कस्मिन् अर्थे तात्पर्यमस्ति, कस्मिन् संकेते तात्पर्यमस्ति। तर्हि तत्र शक्यतावच्छेदक धर्माः
सैन्धव पदस्य नाना जायन्ते अश्वत्वरूप शक्यतावच्छेदकं भिन्नं लवणत्वरूप शक्यतावच्छेदकं भिन्नम् एवं च नानाधर्मावच्छिन्न शक्ति निरूपकतावच्छेदक ऐकधर्मवत्वं सैन्धवपदे अस्ति। इदानीं किमुच्यते? नाना शक्यतावच्छेदकाः नानाधर्मावच्छिन्न अत्र शक्यता अस्ति, तस्मात् अश्वत्वरूप शक्यतावच्छेदकत्वं भिन्नं लवणत्वरूप शक्यतावच्छेदकं भिन्नं। तर्हि शक्यतावच्छेदक भेदः अत्र अस्ति। शक्यतावच्छेदक भेदे संकेत भेदः भवति। तर्हि सैन्धवपदस्य संकेतः अश्वेपि अस्ति एवं च लवणेपि अस्ति। तर्हि पश्यन्तु, यथा तत्र तत्त्वप्रकाशिकायाम् उच्यते तथैव अत्र अस्माभिः प्रतिपाद्यते। संकेतभेदात् तदैव यदा तात्पर्य संदेहः तदैव यदा संकेतभेदः, संकेतभेदात् तदैव यदा शक्यतावच्छेदकभेदः, तर्हि सैन्धवपदे संकेतभेदोऽपि अस्ति, शक्यतावच्छेदकभेदोऽपि अस्ति, तर्हि तत्र संदेहः जायते। इदानीं प्रकृते पश्यन्तु, संदेहस्य अवसरः एव नास्ति। अणुदित् सवर्णस्य च प्रत्ययः इत्यस्मिन् सूत्रे घटकतया प्रविष्टे अण प्रत्याहारे संदेहः एव नास्ति। कुतः संदेहः नास्ति? इदानीं पश्यन्तु, आदिरन्तेन सहेता इत्यनेन सूत्रेण अजादयाः संज्ञाः विधीयन्ते। तर्हि अजादयाः याः संज्ञाः सन्ति तासां संज्ञानां कुत्र संकेतः? अच संज्ञायाः कुत्र संकेतः? इण संज्ञायाः कुत्र संकेतः? यथा वृद्धिपदस्य आदैच रूपे अर्थे संकेतः, गुणपदस्य अदैङ् रूपे अर्थे संकेतः, तथैव प्रकृते अच पदस्य कुत्र संकेतः? तादृश संकेत निरूपिता शक्ति केन बोधिता? तथा आदिरन्तेन सहेता अन्तेन इता सहितः आदिर्मध्यगानां स्वस्य च संज्ञा स्यात्। तर्हि अजादिपदानां संकेतः आद्यन्ताभ्याम् अवयवाभ्याम् अवयवी समुदायः आक्षिप्यते इति मनोरमायां प्रतिपादितमस्ति। तत्र पक्षद्वयमस्ति, तत्र नाहं गच्छामि। भट्टोजिदीक्षितेन आद्यन्ताभ्याम् अवयवाभ्याम् अवयवी समुदायः आक्षिप्यते, किन्तु नागेश भट्टेन तु आद्यन्ताभ्याम् अवयवाभ्याम् स्वघटित अवयवी समुदायः आक्षिप्यते इति तत्र भेदः। तर्हि आद्यन्ताभ्याम् अवयवाभ्याम् स्वघटित अवयवी समुदायः आक्षिप्यते। तर्हि अजादिपदानाम् अकारादि चान्त समुदाय घटक वर्ण बोध्यत्वावच्छिन्ने संकेतः किमागतम्? आदिरन्तेन सहेता इत्यनेन सूत्रेण अच पदस्य संकेतः कुत्र विहितः अथवा शक्ति कुत्र विहिता? तथा च अकारादि चान्त समुदाय घटक वर्ण बोध्यत्वावच्छिन्ने अच पदस्य शक्तिः। तर्हि प्रकृतेऽपि अण् इति प्रत्याहारे अकारादिणान्त समुदाय घटक वर्ण बोध्यत्वावच्छिन्ने शक्तिः। इण प्रत्याहारे इकारादिणान्त समुदाय घटक वर्ण बोध्यत्वावच्छिन्ने संकेतः शक्तिः वा? तर्हि तत्र संदेहस्य अवसरः एव नास्ति। तत्र संकेत भेदः एव नास्ति। संकेत भेदा नास्ति तर्हि शक्यतावच्छेदक भेदोऽपि नास्ति। एवं च तत्र शक्यतावच्छेदका भेदे शक्यतावच्छेदक भेदाभावे संकेत भेदाभावः, संकेत भेदाभावे तत्र संदेहाभावः। एवं च यथा अजादि पदेषु
अकारादि चान्त समुदाय घटक वर्ण बोध्यत्वावच्छिन्ने संकेतः तथैव तत्रापि संकेतः एवं च संकेत भेदाभावात् यथा यथा तत्र संकेत भेदः अस्ति कुत्र सैन्धव पदे तथा अत्र संकेत भेदः नास्ति। सैन्धव पदस्य अश्वे लवणे च संकेतः अस्ति किन्तु प्रत्याहाराणां तु सर्वेषामपि अकारादि चान्त समुदाय घटक वर्ण बोध्यत्वावच्छिन्ने एव संकेतः नाम अकारादि समुदायत्वावच्छिन्ने एव संकेतः अस्ति। तस्मात् संकेत भेदाभावात् कथमत्र संदेहः अत्र संदेहस्य अवसरः एव नास्ति। एवं च इति विषयः तत्र भूतिटीकाकारेण उपस्थापितः। स च विषयः इदानीं पठ्यते चेत् झटित्येव बुद्धौ आरोहति। ननु आदिरन्त्येन इत्यनेन शास्त्रेण आद्यन्ताक्षिप्त समुदाय घटक बोध्यस्यैव अजादिपद प्रतिपाद्यतायाः बोधितत्वेन प्रकृतस्थले नाम अनुदित सवर्णस्य च प्रत्ययः इत्यस्मिन् सूत्रे अकारादि णकारान्त समुदाय अंतःपाति वर्ण अंतःपाति नाम अवयवत्वेन घटक इति अर्थः। अकारादि णकारान्त समुदाय अंतःपाति वर्ण बोध्यत्व रूप अणपद संकेतः। तर्हि अणपदस्य संकेतः कुत्र अस्ति? अकारादिणान्त समुदाय घटक अंतःपाति वर्ण बोध्यत्वे संकेतः। तस्मात् संकेततावच्छेदक कुक्षौ किमस्ति? अणपदस्य यत्र संकेतः तर्हि संकेततावच्छेदक कुक्षौ किं प्रविष्टमस्ति? समुदायः अकारादिणान्त समुदायः प्रविष्टः। तदेव लिख्यते समुदायस्य अकारादि णान्तत्वेन अनुगत रूपेण प्रवेशात्। अनुगतम नाम निश्चित रूपेण प्रवेशात् संकेत भेदाभावः। संकेत भेदा एव नास्ति यतो हि संदेहः संकेत भेदे भवति। तस्मात् तत्र संकेत भेदाभावे कथं तात्पर्य संदेहः? तात्पर्य संदेहः एव नास्ति। तात्पर्य संदेहस्य तत्र अभावः नितरां सिद्ध्यति। तत्र दृष्टान्तमपि उपस्थाप्यते। कथं? कश्चित् पशुपदम् उदचीचरत्। कश्चित् पशुपदम् उदचीचरत्। तत्पदं श्रुत्वा या श्रोता भवति किं सः एवं चिन्तयति? किम् अयं पीतलाङ्गूलावच्छिन्न बोधतात्पर्येण अयं जनः एतत् पशुपदम् उदचीचरत् आहो श्वेतलाङ्गूलावच्छिन्न बोधतात्पर्येण अयम् एतत् पशुपदम् उदचीचरत् इति न कश्चित् सन्दिहानः भवति। पशुपदस्य शक्तिः पशुत्वावच्छिन्ने अस्ति। तत्र विशेषरूपेण लाङ्गूलस्य अप्रवेशात् तदर्थ निरूपित शक्ति विषये श्रोतुः प्रवृत्तिरेव न भवति। पशुपदं श्रुत्वा पीतलाङ्गूलावच्छिन्न बोधतात्पर्येण अयम् एतत् पदम् उदचीचरत् उच्चारितवान् अथवा श्वेतलाङ्गूलावच्छिन्न बोधतात्पर्येण अयम् एतत् पदम् उच्चारितवान् इति न कश्चित् सन्दिहानः भवति। कुतः? पशुपद शक्तौ लाङ्गूलस्य विशेषत्वरूपेण प्रवेशाभावात्। एवं न भवति खलु लोके? तथैव प्रकृतेऽपि अणपदम् इति श्रुत्वा किम् अण इति पदं वर्णत्रयबोधतात्पर्येण भगवान् पाणिनि उदचीचरत् आहो वर्णचतुर्दशबोधतात्पर्येण भगवान् पाणिनि उदचीचरत् इति न खलु सन्देहः। एवं न भवति यथा पशुपदं श्रुत्वा पीतलाङ्गुलावच्छिन्न बोधतात्पर्येण श्वेतलाङ्गुलावच्छिन्न बोधतात्पर्येण न कश्चित् सन्दिहानो भवति। कथं? तत्र लाङ्गूलस्य पशुपदशक्तौ विशेषत्वरूपेण प्रवेशाभावात् तथैव अत्रापि अणादि पदे नाम अणपद संकेततावच्छेदक कुक्षौ अणपद संकेततावच्छेदक कुक्षौ विशेषत्वरूपेण
त्रयस्य वर्णचतुष्टयस्य वा अप्रवेशात् प्रवेशाभावः अस्ति तर्हि तत्र अणपदसङ्केततावच्छेदककुक्षौ कस्य प्रवेशः अस्ति तर्हि तत्र समुदायस्य अकारादीनान्तत्वेन अनुगतरूपेण तादृशस्य तत्र प्रवेशः अस्ति। एवं च तदेव अत्र लिख्यते न हि पश्वादिपदं शृण्वन् किं पीतलाङ्गूलावच्छिन्नबोधतात्पर्येण अयम् एतत् पशुपदम् उदचीचरत् उत श्वेतलाङ्गूलावच्छिन्नबोधतात्पर्येण एतत् पशुपदम् उदचीचरति इति कश्चित् सन्धिहानो भवति न भवतीत्यर्थः। लाङ्गूलस्य पशुपदशक्तौ विशेषरूपेण प्रवेशाभावात् इति तत्र भूतिकारेण संशयः उपस्थापितः। नाम सन्देहस्य अवसरः एव नास्ति। कथं भवद्भिः अत्र प्रतिपाद्यते सन्देहः? इदानीम् अवतरणे एव अस्माभिः उच्यते परिभाषा न स्पष्टा अस्ति, तत्र सन्देहः एव नास्ति। यतः सन्देहः भविष्यति तदानीमेव खलु परिभाषायाः अवतरणं भविष्यति। अत्र सन्देहस्य शङ्कालेशः अपि नास्ति। तदा उच्यते सत्यम्। भूतिटीकाकारः कथयति सत्यं यदि अणपदसङ्केततावच्छेदककुक्षौ केवलं समुदायस्य अकारादि णकारान्तत्वेन अनुगतरूपेण प्रवेशः एव अङ्गीक्रियते तदानीम् अयुणसूत्रे णकारस्य उच्चारणं व्यर्थं, णकारानुबन्धस्य वैयर्थ्यापत्तिः। कथम्? अणपदेनैव सर्वत्र इष्टसिद्धिः। सूत्रे अयुण् इत्यत्र सूत्रे णकारस्य वैयर्थ्यापत्तिः। अतः वैयर्थ्यापत्तिप्रसङ्गभिया अत्र ईदृशस्य अनुगतरूपधर्मस्य सङ्केततावच्छेदककुक्षौ प्रवेशस्य अनभ्युपगमात् ईदृशस्य अनुगतरूपधर्मस्य सङ्केततावच्छेदककुक्षौ प्रवेशस्य अनभ्युपगमः। तर्हि किं तत्र कीदृशस्य तत्र अनुगतरूपस्य धर्मस्य प्रवेशः? तदा कथयति त्रिकवृत्ति चतुर्दशवृत्तयोः व्याप्यव्यापकयोः अन्यतमत्वयोरेव सङ्केततावच्छेदककुक्षौ कल्पनेन नानाशक्तित्वात् नानासङ्केतात् शक्यतावच्छेदक भेदः। तस्मात् शक्यतावच्छेदक भेदात् संकेतभेदः, संकेतभेदात् अत्र सन्देहः अस्त्येव। किमागतं सन्देहात्र कथं भविष्यति? यदि अणपदसङ्केततावच्छेदककुक्षौ केवलं समुदायस्य अकारादीनान्तत्वेन अनुगतरूपेण प्रवेशः यदि कथ्यते तदानीम् अयुणसूत्रे णकारस्य वैयर्थ्यापत्तिः। अतः णकार वैयर्थ्यापत्तिप्रसङ्गभिया अस्माभिः ईदृशस्य अनुगतरूपधर्मस्य शक्यता अणपदशक्यतावच्छेदकतायाः अनभ्युपगमः, तत्र तादृश अभ्युपगमः स्वीकारः नास्ति। कथं तर्हि शक्यतावच्छेदककुक्षौ अनुगतधर्मस्य अभ्युपगमः? त्रिकवृत्तिचतुर्दशवृत्तयोः व्याप्यव्यापकयोः नाम त्रित्वावच्छिन्नबोधतात्पर्येण आ इ उ इति त्रित्वावच्छिन्नवर्णबोधतात्पर्येण अण् इति पदम् अथवा चतुर्दश बोधतात्पर्येण अण् इति पदम् उदचीचरत् भगवान् पाणिनिः इति अन्यतमत्वयोरेव संकेततावच्छेदकतायाः। तर्हि अन्यतमत्वरूपेण संकेततावच्छेदकत्वात् तात्पर्यसन्देहः अवश्यम् आयाति इति रीत्या तत्र सन्देहस्य उपादानं कृतमस्ति। तदग्रे कथयति वस्तुतस्तु इदानीं भूतटीकाकारः अन्यत् मतम् उपस्थाप्य इदानीम् इतोपि
यद् वैयाकरणानां सर्वेषाम् अभिमतं मतमस्ति तद् उपस्थाप्यते। इदानीं पश्यन्तु, प्रत्याहारं वयम् इदानीं प्रत्याहारस्य निर्माणं कुर्मः। प्रत्याहारस्य निर्माणं कथं भवितुमर्हति? आदिरन्तेन सहेता इत्यनेन सूत्रेण प्रत्याहारः निर्मीयते। अन्तेन इता सहितः आदिर्मध्यगानां स्वस्य च संज्ञा स्यात् इति खलु सूत्रस्य अर्थः। किन्तु पश्यन्तु, अन्त्येन इदानीम् अचिति प्रत्याहारः निर्मेयः। तर्हि अन्त्येन इत संज्ञकेन चकारेण, अयौच इत्यत्र इत संज्ञकः चकारः, अन्त्येन इत संज्ञकेन चकारेण सहितः आदिः अकारः नास्ति, यतोहि साहित्यं नाम अव्यवधानत्वरूपम्। इदानीम् अत्र व्यवधानम् अस्ति। अन्तेन इत संज्ञकेन अयौच घटक चकारेण आदेः अकारस्य साहित्यमेव नास्ति, मध्ये बहूनां वर्णानां प्रविष्टत्वात् प्रत्याहारस्य सिद्धिरेव न भवति, यतोहि साहित्यपदस्य तत्र निवेशः अस्ति। साहित्यस्य निवेशात् साहित्यं तावत् अव्यवधानेन भवति, तत्र व्यवधानस्य सत्त्वात् प्रत्याहारस्य असिद्धिः। तर्हि कथं प्रत्याहारस्य सिद्धिर्भविष्यति इति मनसि कृत्य भूतिटीकाकारः तत्र आद्यन्तेन सहेता इति सूत्रे आद्यन्तयोः स्वसदृशे लक्षणा विहिता। यतोहि साहित्यस्य अभावः अस्ति, तर्हि लक्षणायां स्वीकृतायाम् इदानीं साहित्यस्य लाभः आञ्जस्येन भविष्यति। कथं? तर्हि सूत्रस्य स्वरूपं नाम आदिरन्तेन सहेता इति सूत्रस्य कीदृशः अर्थः भविष्यति तदा तत्र भूतिटीकायां लिख्यते, तदेव मया इदानीम् उच्यते। अन्तेन इत सदृशेन सहितः यः आदिसदृशः स्वघटक वर्णनिष्ठ अनियोगिता निरूपक सादृश्य प्रतियोगित्वेन विवक्षित वर्णनिष्ठ अंतता निरूपकस्य स्वघटक वर्णनिष्ठ प्रतियोगिता निरूपक सादृश्य प्रतियोगित्वेन विवक्षित वर्णनिष्ठ आदिता निरूपकस्य समुदायस्य घटकानां संज्ञा इति अस्य सूत्रस्य अर्थः भवति। पुनरेकवारम् उच्यते, आदिरन्तेन सहेता इति सूत्रस्य कीदृशः अर्थः? तर्हि अन्तेन इत सदृशेन सहितः आदिसदृशः स्वविशिष्टानां संज्ञा, वैशिष्ट्यं च अत्र सम्बन्धद्वयेन गृहीतमस्ति। स्वघटक अनियोगिक सादृश्य प्रतियोगिता निरूपक प्रतियोगित्वेन विवक्षित वर्णनिष्ठ अंतता निरूपकस्य स्वघटक अनियोगिक सादृश्य प्रतियोगित्वेन विवक्षित वर्णनिष्ठ आदिता निरूपकस्य समुदायस्य घटकानां संज्ञा इति आदिरन्तेन इति संग्राहक वाक्यार्थस्य नाम लक्षणया संग्राहक वाक्यार्थस्य सर्वाभिमतत्वेन सर्वेषां वैयाकरणानाम् अस्मिन्नर्थे अभिमतम् अस्ति। एवं च कथम अस्य समन्वयः, अस्य सूत्रस्य समन्वयः कथम अस्माभिः क्रियते? इदानीं पश्यन्तु, पूर्वं यदा लक्षणा न कृता तदानीं प्रत्याहारस्य सिद्धिः न जायते। कथं न जायते? तत्र साहित्यस्य अभावः। लक्षणायां कृतायां तु साहित्यस्य कथं लाभः तदा उच्यते। इदानीम् अणुदित् सवर्णस्य च प्रत्ययः इत्यस्मिन् सूत्रे अण् इति प्रत्याहारः अस्ति। इदानीम् अण् इति पदस्य कुत्र शक्तिः इति ज्ञानं नास्ति, तद् ज्ञानार्थम् आदिरन्तेन सहिता तत्र उपतिष्ठते। यतोहि संज्ञासूत्रस्य तत्र अवश्यम् उपस्थितिः वक्तव्या, नाम संज्ञासूत्रयोः द्वयोः कथम् उपकारक भावः इति अन्यः विषयः। नाम इदानीम् आदिरन्तेन सहिता इदमपि संज्ञासूत्रम्, अणुदित् सवर्णस्य च प्रत्यय इदमपि संज्ञासूत्रं, तर्हि उभयोः संज्ञासूत्रयोः परस्परम् उपकारक भावः कथं भवितुमर्हति? यतोहि न हि भिक्षुका भिक्षुकं याचते सत्यन्यस्मिन् अभिक्षुके इति तत्र उक्तमस्ति।
तथापि तथापि अस्मिन् विषये क्वचित् संज्ञाशास्त्रयोः अप्रधानभूतयोः अपि उपकारकभावः अस्ति। अन्यथा देवदत्त इत्यत्र अव्यवस्थापत्तिः तत्र मनोरमायां प्रतिपादितमस्ति, तत्र नाहं गच्छामि, भवतु। तर्हि इदानीम् अण् इत्यस्य कुत्र शक्तिः इति बोधनार्थम् आदिरन्तेन सहेता इति सूत्रम् उपतिष्ठते। तेन किमुच्यते? अन्त्येन इत संज्ञकेन। इदानीं सूत्रे णकारः इत संज्ञकः नास्ति, तस्य उपदेशाभावात्। इत संज्ञकाभावे तत्र इत्वं नास्ति। अतः अन्त्यः यः चकारः अण् घटकीभूतः तस्य इत्वं नास्ति। तत्र साहित्यमस्ति, यतोहि णकारेण सहितः अकारः अस्ति, अव्यवधानेन साहित्यं तत्र अस्ति, किन्तु तत्र णकारः इति संज्ञकः नास्ति। यत्र 14 सूत्रेषु णकारः इति संज्ञकः अस्ति तत्र साहित्यं नास्ति। एवं च यत्र साहित्यं तत्र नेत्वं, यत्र न साहित्यं तत्र इत्वं। कथं संगतिः? तर्हि तत्र सादृश्यं स्वीकृतम्। इदानीम् अन्तेन इत संज्ञकेन चकारेण अण् प्रत्याहार अन्तेन इत संज्ञकेन णकारेण सदृशः। तर्हि 14 माहेश्वर सूत्रेषु लण् सूत्रे यः णकारः स च णकारः इत संज्ञकः, तेन इत संज्ञकेन णकारेण सदृशः कुत्र अस्ति? प्रत्याहारे अण् प्रत्याहारे णकारः, तेन णकारेण सहितः अण्। इदानीं साहित्यमस्ति। तर्हि सादृश्यस्य प्रतियोगी वर्णसमाम्नाये ये वर्णा ते सन्ति। प्रतियोगिनः वर्णसमाम्नाये ये अनुबन्धाः ते प्रतियोगिनः सन्ति। अनियोगिनः प्रत्याहारेषु विद्यमानाः एव अनुबन्धाः नाम वर्णाः एव अनियोगिनः सन्ति। तर्हि स्वघटक स्वपदेन अत्र प्रत्याहारः, तद् घटक अनियोगी वर्णः णकारः तद् सदृश प्रतियोगित्वेन विवक्षितः। तत्र प्रतियोगिता कुत्र भवति? वर्णसमाम्नाये सूत्रेषु विवक्षितः। अयौच इत्यत्र चकारः, तेन चकारेण सहितः णकारेण सहितः अच प्रत्याहारः एव अस्माभिः आदौ निर्मीयते, अतः मुहुर्मुहुर् तस्यैव विवरणम् आयाति। एवं च इदानीं किम् आगतम्? अन्त्य इत सदृशः सहितः यः आदिसदृशः स्वघटक अनियोगिक सादृश्य प्रतियोगित्वेन। तर्हि अन्त्य इत सदृशेन सहितः आदिसदृशः अयुण् इत्यत्र अकारः तद् घटक अनियोगिक सादृश्य प्रतियोगित्वेन विवक्षितः वर्णः अन्तः वर्णः, अन्त्यः वर्णः। अत्र अन्तता निरूपकस्य पुनः आदिवर्णे आदेः वर्णस्य यदा ग्रहणं तदानीमपि तथैव वक्तव्यं। स्वघटक अण् इति स्वपदेन अण् इति प्रत्याहारः, तद् घटकः वर्णः अनियोगित्वेन तत् सादृश्य प्रतियोगित्वेन विवक्षितः वर्णनिष्ठ आदिता निरूपकः। तादृश समुदायस्य घटकानां नाम स्वाविशिष्टानां घटकानां संज्ञा इति आदिरन्तेन सूत्रेण अर्थः प्रतिपाद्यते। इदानीं किमागतम्? अनेन सूत्रेण यदा अस्माभिः संज्ञा क्रियते तदानीं पश्यन्तु, लण् अय्युण् सूत्रे अण् इति प्रत्याहारः निर्मेयः। तदा भूतिटीकाकारः कथयति सूत्रस्थ अण् घटकस्य णकारस्य अय्युण् सूत्र घटक णकार सदृशत्वेन विवक्षायाम्। इदानीं कुत्र विवक्षा क्रियते? अण् प्रत्याहारे अय्युण् सूत्र घटक णकार सदृशत्वेन विवक्षा क्रियते, अथवा षष्ठे सूत्रे लण् घटके णकार सदृशत्वेन विवक्षा वा क्रियते। तर्हि आदौ अय्युण् सूत्रस्थ णकार सदृशत्वेन विवक्षायाम् अकारस्य अय्युण् सूत्र घटक अकार सदृशत्वेन विवक्षायां च अण् पदस्य शक्यतावच्छेदकत्व कुक्षौ किं प्रविष्टं? वर्णत्रयम् आ इ उ एतद् वर्णत्रयं प्रविष्टं। यदि च अण् प्रत्याहार घटक णकारस्य
लण सूत्र घटक णकार सदृशत्वेन विवक्षा तदानीं वर्ण चतुर्दश वृत्ति समुदायस्य अणपद शक्यतावच्छेदक कुक्षौ प्रवेशः। एवं च किमागतम् आदिरन्तेन सहेता इति सूत्र विवक्षया अण इति पदस्य शक्तिः वर्णत्रयबोधकत्वेनापि भवितुमर्हति वर्णचतुर्दशबोधकत्वेनापि भवितुमर्हति। तर्हि अण इति पदं वर्णत्रयबोधकत्वेन भगवान् पाणिनिः उदचीचरत् अथवा वर्णचतुर्दशबोधतात्पर्येण उदचीचरत् इति अवश्यं तत्र अणुदित सवर्णस्य च प्रत्ययः इत्यस्मिन् सूत्रे संशयः सन्देहः जायते एव, तात्पर्य संदेहः तत्र जायते एव। तर्हि तत्र तात्पर्यस्य संदेहस्य यावन् निवृत्तिर्न भविष्यति तावत् निर्णयात्मकः शाब्दबोधः कर्तुं न शक्यते। तदेव अत्र भूतिटीकाकारेण लिखितमस्ति, एकवारं पठ्यते। अन्तेन इति सदृशेन सहितः आदिशब्दतः स्वघटक अनियोगिक सादृश्य प्रतियोगित्वेन विवक्षित वर्णनिष्ठ आदिता निरूपकस्य स्वघटिक वर्णनिष्ठ प्रतियोगित्वेन विवक्षित अंतता निरूपकस्य समुदायस्य घटकानां संज्ञा इति आदिरन्तेन संग्राहक वाक्यार्थस्य सर्वाभिमतत्वेन सूत्रस्थ समन्वयः क्रियते। सूत्रस्थ अण घटकणस्य अयुण सूत्रस्थणकार सदृशत्वेन विवक्षायाम् अकारस्य अयुण सूत्रस्थ सूत्र घटक अकार सदृशत्वेन च विवक्षायाम् अण पद शक्यतावच्छेदक कुक्षौ आ इ उ इत्येतत् तृतीय वृत्ति समुदायस्य प्रवेशः। एवमेव अण प्रत्याहारे णकारस्य लण घटकणकार सदृशत्वेन विवक्षायां च तादृश णान्त चतुर्दश वर्ण समुदायस्य अणपद शक्यतावच्छेदक कुक्षौ प्रविष्टत्वात् यथा पीलु शब्दः फले वृक्षे च शक्तः नाम पीलु शब्दस्य अर्थद्वये संकेतः वृक्षे फले च तदेव लिख्यते पीलुत्वस्य इव। यथा पीलु शब्दः अर्थद्वये वर्तते तथैव पीलुत्वस्य इव अत्र शब्दस्य ऐक्ये अपि एकः शब्दः अण इति शब्दः एकः पीलु इति शब्दः एकः। अत्र दृष्टान्तः पीलु शब्दस्य दाष्टान्तिकत्वम् अण शब्दस्य ऐक्येपि अर्थस्य भेदात् शक्यतावच्छेदक भेदेन संकेत भेदेन तात्पर्य संदेहः समुचितः एव इति दिक्। एवं रीत्या अवतरणे महान् विचारः भूतिटीकाकारेण कृतः अस्ति। अग्रे परिभाषाया व्याख्यानं तावत् क्लिष्टं नास्ति, अवतरणे एव महान् विचारः। इत्थं भूतिटीकायाः अध्यापने अस्माकं परमगुरवः परमेश्वर श्रीमन्तः राम मनोहर मिश्र महाभागाः दक्षाः आसन्। ते यदा भूतिं पाठयन्ति स्म तदा गुरवः वदन्ति तथा तेषाम् उपस्थितिः आसीत्। यथा अस्माकं मनसि सर्वदा ईश्वरस्य स्थितिः भवति, गुरोः स्थितिः भवति, तथैव तेषां मनसि ग्रन्थस्य उपस्थितिः आसीत् इति तत्र गुरवः अध्यापनकाले उक्तवन्तः। एतावता अवतरणे ये विचाराः ते भूतिटीकायां यथा मया ज्ञातः तथा अत्र उपस्थापिताः। व्याख्यानतो विशेष प्रतिपत्तिर्नहि संदेहाद लक्षणम् इति इदानीम् अण प्रत्याहार घटित सूत्रे संदेहः इण प्रत्याहार घटित संदेहः तर्हि तस्य संदेहस्य निवृत्ति कथं भविष्यति तस्मात् परिभाषा आयाति व्याख्यानतो विशेष प्रतिपत्तिः न हि संदेहाद लक्षणम्। इदानीं परिभाषायाः किञ्चित् पृथक्कृत्य अस्माभिः उच्यते। विशेषस्य प्रतिपत्तिः विशेष प्रतिपत्तिः विशेष पदेन अत्र किं गृह्यते परिभाषायां तदा नागेश भट्टः व्याख्याने लिखति विशेषस्य अन्यतराद्यर्थ रूपस्य अत्र विशेष पदेन अन्यतर रूपस्य अन्यतम रूपस्य च ग्रहणं नाम
विशेषस्य ज्ञानं कदा भवति? द्वयोः एकस्य बहूनां मध्ये वा एकस्य ज्ञानं कदा भविष्यति? यदा तत्र कश्चन उपायः भविष्यति। तर्हि विशेषस्य द्वयोः मध्ये एकस्य आदिपदेन विशेषस्य अन्यतरार्थरूपस्य अन्यतमार्थरूपस्य आदिपदेन अन्यतमस्य बोधः। अदेव तत्र स्वयं आदिपदं बहुकोटिकसंशये अन्यतमपरिग्रहाय अन्यतमार्थस्य प्रतिपत्तिः कथं भविष्यति? प्रतिपत्तिः नाम निश्चयः विशेषस्य विशेषधर्मस्य नाम द्वयो मध्ये एकस्य बहूनां मध्ये एकस्य वा प्रतिपत्तिः निर्णयः कथं भविष्यति? तदा कथयति व्याख्यानात्। अत्र विशेषस्य प्रतिपत्ति विशेष प्रतिपत्ति इत्यत्र कर्मणि षष्ठ्यन्तेन षष्ठी समासः। अत्र विशेषस्य विशेषकर्मक प्रतिपत्तिः इति बोधः। तर्हि कर्मणि च इत्यनेन अत्र निषेधः षष्ठी समासस्य कस्मान्न भवति इति तु अत्र न निक्षेपणीयं। यतोहि यत्र उभय प्राप्तौ कर्मणि इत्यनेन कर्मणि षष्ठी भवति तत्रैव कर्मणि च इत्यनेन प्रतिषेधो भवति। यत्र तु कर्तृकर्मणो कृति इत्यनेन षष्ठी भवति तत्र कर्मणि च इत्यनेन समास निषेधः न प्रतिपाद्यते इति समासे व्यवस्थापितमस्ति। तस्मात् अत्र या षष्ठी अस्ति सा कर्मणि षष्ठी कर्तृकर्मणो कृति इति सूत्रेण विहिता, न तु उभय प्राप्तौ कर्मणि इत्यनेन। उभय प्राप्तौ कर्मणि सूत्रेण तत्रैव षष्ठी भवति यत्र कर्तरि कर्मणि च प्राप्नोति, अत्र केवलं कर्तरि एव प्राप्नोति कर्मणि न प्राप्नोति। कर्तुः अनुक्तत्वात् कर्तुः अत्र अनुपादानात् तस्य उभय प्राप्तौ कर्मणि इति शास्त्रस्य अत्र न प्रवृत्तिः, अपि तु कर्तृकर्मणो कृति इति सूत्रेणैव अत्र कर्मणि षष्ठिः। तस्मात् तत्र षष्ठी समासे न काचित् अनुपपत्तिः। तर्हि विशेषस्य अन्यतराद्यर्थरूपस्य प्रतिपत्तिः निर्णयः कस्मात् भवति? व्याख्यानात्। विशेषेण आख्यानेन जायते, विशेषेण आख्यानेन प्रतिपत्तिः निर्णयः निश्चयः भवति। तर्हि तच्च व्याख्यानं कस्य ग्राह्यं? न अस्मदादिकृतं व्याख्यानं ग्राह्यं, अपि तु भाष्यकारादीनामेव व्याख्यानम् अत्र ग्राह्यं। तदेव अत्र नागेशभट्टेन कथ्यते व्याख्यानात् शिष्टकृतात् व्याख्यानात् इत्यर्थः। तर्हि के शिष्टाः? भूतिटीकाकारः कथयन्ति शब्दधर्मिक साधुत्व प्रकारक यथार्थ ज्ञानवान इत्यर्थः। यः अखिल शब्द धर्मिक साधुत्व प्रकारक ज्ञानवान अस्ति सः एव अत्र शिष्टः। तथा भूता शिष्टः केवलं सूत्रकारः वार्तिककारः भाष्यकारः एव, इतरे न। यतोहि तेषां बुद्धौ सर्वेपि शब्दाः साधुत्वेन उपस्थिताः इति यथार्थ ज्ञानं न भवति। तर्हि अखिल शब्द धर्मिक साधुत्व प्रकारक यथार्थ ज्ञानवान सः एव अत्र शिष्टः। भगवान् भाष्यकारस्तु प्रचोदरादीन् यथोपदिष्टम् इत्यत्र सूत्रे शिष्टस्य लक्षणं विलक्षणं करोति। अस्मिन् आर्यावर्ते आर्यावासे ये ब्राह्मणाः कुम्भीधान्याः अलोलुपाः अगृह्यमाणकारिणाः ते किंचिद अंतरेण कस्याश्चिद विद्यायाः पारंगताः तत्र भवन्तः शिष्टाः इति तत्र शिष्टस्य लक्षणं कृतमस्ति। एतादृशाः शिष्टाः अत्र अस्माभिः कुत्र वा अवलोक्यन्ते? न सन्त्येव। तस्मात् तादृशस्य लक्षणस्य अत्रापि निवेशः अस्ति, अत्रापि संगतिः करणीयः अस्ति। अन्यत्र चरकेपि वस्तुतत्त्वस्य कार्ष्णेन ज्ञानवान् रागादिवशादपि यो नान्यथावादी सः शिष्टः। इत्थं भूतस्य शिष्टस्य व्याख्यानम् एव निर्णयजनकं भवति, न तु अस्मदादिकृतं व्याख्यानम्। अस्मदादिकृतं व्याख्यानं तदैव निर्णयजनकं भवति यदा भाष्यसम्मतं भवति, सूत्रकारसम्मतं भवति। वररुचि
वार्तिककार सम्मतं भवति तदानीमेव अतएव व्याख्यानात् शिष्टकृतात् व्याख्यानात् प्रतिपत्तिः निश्चयः यतः तत्र परिभाषायां हि इति निपातपदं प्रविष्टमस्ति तस्य निपातस्य अत्र हेतुत्वम् अर्थः अतएव तत्र यतः इति पदम् उपस्थापयति यतः संदेहात् शास्त्रम् शास्त्रस्य अत्र अध्याहारः उपस्थितत्वात् यतो हि संदेहात् शास्त्रम् अलक्षणम् बोधजनकराहित्यम् इत्यर्थः संदेहात् शास्त्रम् बोधजनकराहित्यम् इत्यर्थः लक्षणम् इत्यस्य मदुक्तरीत्या अर्थः बोधजनकराहित्यम् इदानीं लक्षणम् इत्यस्य अर्थः नागेश भट्टः कथयति अननुष्ठापकं लक्षणम् अलक्षणं तथा न अननुष्ठापकं लक्षणम् अलक्षणम् इत्यस्य लक्षणं नागेश भट्टः कथयति अननुष्ठापकं लक्षणम् अननुष्ठापकं लक्षणम् इत्यस्य कः अभिप्रायः अनिर्णयजनकं लक्षणम् इत्यर्थः नाम निर्णयजनकरहित लक्षणं नाम अत्र सूत्रम् अत्र लक्षणपदेन सूत्रं किन्तु यल्लक्षणस्य अनुष्ठापकं लक्षणम् इत्यर्थः क्रियते तत्र यत् लक्षणपदं तस्य लक्षणपदस्य तु बोधजनकराहित्वम् इत्यर्थः संदेहात् शास्त्रम् अलक्षणम् अननुष्ठापकम् अननुष्ठापकं लक्षणम् इत्यस्य अर्थः भूतिकारः अपि टीकायां कथयति शब्द विशेष धर्मिक साधुत्व प्रकारक निश्चय जनक अभाववत् अलक्षणम् इत्यर्थः अननुष्ठापकम् इत्यर्थः यतो हि शास्त्रम् अनुष्ठापकत्वाय भवति नाम शास्त्रस्य कार्यम् अनुष्ठापकत्वं निर्णयजनकत्वं किन्तु इदानीं संदेहात् अलक्षणम् अननुष्ठापकं लक्षणम् अलक्षणं तथा न कुतो न तथा अननुष्ठापकं लक्षणम् अलक्षणं कस्मान्न शास्त्रस्य निर्णयजनक औचित्यात् यतो हि शास्त्रं किं करोति निर्णयं करोति निर्णयजनकम् औचित्यम् एव शास्त्रस्य इमानि सर्वाणि शास्त्राणि किम् अनिर्णयजनकाय प्रणीतानि निर्णयः मा जायताम् इत्येतदर्थं प्रणीतानि न शास्त्राणां प्रयोजनं तु निर्णयकत्वमेव निर्णयजनकानि एव शास्त्राणि तर्हि निर्णयजनकशास्त्रस्य औचित्यात् संदेहात् शास्त्रम् अलक्षणम् अननुष्ठापकं लक्षणं तथा न मन्तव्यम् कुतः शास्त्रस्य निर्णयजनकत्व औचित्यात् शास्त्रं तु निर्णयं करोति इति यतो हि असंदिग्ध अनुष्ठान सिद्ध्यर्थे अत्र शास्त्रे तर्हि शास्त्रस्य निर्णयजनकत्वम् इत्येतावता आगतं तर्हि अस्मिन् व्याकरणशास्त्रे संदिग्धानुष्ठानं किमर्थं विधीयते असंदिग्ध अनुष्ठान सिद्धि अनुष्ठानं नाम शब्द प्रयोगः असंदिग्ध शब्द प्रयोग सिद्ध्यर्थम इदं शास्त्रम् असंदिग्धानुष्ठान सिद्ध्यर्थम नाम संदेह रहित शब्द प्रयोग सिद्ध्यर्थ जनकम इदं शास्त्रम् तादृशे शास्त्रे संदिग्ध उच्चारणम् आचार्येण किमर्थं क्रियते अय्युण सूत्रे एकाणकारः लण सूत्रे अपरः णकारः तर्हि अत्र णकारद्वय किमर्थं यतो हि णकारद्वय प्रवेशादेव अणप्रत्याहारे संदेहः आयाति तर्हि असंदिग्ध अनुष्ठान सिद्ध्यर्थे संदेह रहित शब्द प्रयोग सिद्ध्यर्थे अत्र शास्त्रे संदिग्ध उच्चारण रूप आचार्य व्यवहारेण किं ज्ञाप्यते तथे तदा उच्यते संदेह निवृत्तेः व्याख्यान अतिरिक्त निमित्त अनपेक्षत्वं ज्ञाप्यते इत्यर्थः किं ज्ञाप्यते इदानीम् असंदिग्ध अनुष्ठानाय इदं शास्त्रं
तर्हि तस्मिन् असन्दिग्ध अनुष्ठान सिद्ध्यर्थ रूपे शास्त्रे संदेहजनकम् उच्चारणम् आचार्येण, अत्र आचार्य पदेन महेश्वरः, आचार्येण महेश्वरेण संदिग्धजनकम् उच्चारणं किमर्थं कृतं तद्बोधयति। किं बोधयति? संदेह निवृत्ति अस्मिन् शास्त्रे व्याख्यान अतिरिक्त निमित्त अनपेक्षत्वं बोध्यते। नाम व्याख्यानेनैव संदेह निवृत्तिः इति ज्ञापनार्थम् असंदिग्ध अनुष्ठान सिद्ध्यर्थे शास्त्रे संदिग्ध रूप उच्चारणम् आचार्येण महेश्वरेण कृतम्। इदानीं पुनः प्रश्नः, संदेह निवृत्तेः व्याख्यानेनैव बोध्यते इति अनुक्त्वा अत्र नयद्वयस्य प्रवेशः विहितः। नाम संदेह निवृत्तेः व्याख्यान अनतिरिक्त निमित्त अनपेक्षत्वम् इति नयद्वयस्य तत्र उपादानं किमर्थं? यदि साक्षात् एवमेव उच्येत संदेह निवृत्तेः व्याख्यान अपेक्षत्वं बोध्यते, नाम व्याख्यानेनैव इति उक्त्वा एव अर्थस्य अत्र लाभः जायते। व्याख्यान अतिरिक्त निमित्त अनपेक्षित्वं बोध्यते इति वक्रोक्त्या किं वा प्रयोजनं? तर्हि तत्र अयम् अभिप्रायः, व्याख्यान अतिरिक्त निमित्तकत्वेन, अर्थात व्याख्यान अतिरिक्त निमित्तेन येन केनचित् अन्येन उपायेन अस्माभिः संदेहस्य निवृत्ति नाङ्गीक्रियते। संदेहस्य निवृत्ति व्याख्यानेनैव, न तु व्याख्यान अतिरिक्त निमित्तत्वेन। अवगतम्? एतावता किम् आगतं? क्वचित् व्याकरणशास्त्रे व्याख्यानेन व्याख्यान अतिरिक्तेन संदेहस्य निवारणं जायते, तत्र केवलं व्याख्यानेनैव संदेहस्य निवृत्ति नान्येन केनचित् उपायेन इति बोधनार्थम् एव तत्र वक्रोक्तया नयस्य द्वयस्य उपादानम् अत्र भट्टनागेशेन विहितमस्ति। कुत्र अस्ति तथा? यथा एकं सूत्रमस्ति, हृदयस्य हृदयण लाशेषु इति तत्र सूत्रमस्ति। हृदयस्य हृदयण यद्लाशेषु इति। हृल्लेखः, हृद्यं, हार्दं, हृल्लासा इत्यादीनि तत्र रूपाणि भवन्ति। इदानीं तत्र सूत्रे सन्देहः अस्ति, अणपदस्य उपादानेन लेखशब्दस्य उपादानं व्यर्थं। कुतः तत्सूत्रं? तत्सूत्रे अण इति प्रत्ययस्य उपादानम् अस्ति। तर्हि अण प्रत्ययेन प्रत्ययत्वात् तदन्त विधिना अण्णन्तस्यापि ग्रहणं भवितुम् अर्हत्येव। अणपदेन अण्णन्तस्य ग्रहणं भवितुम् अर्हति, तस्मात् लेखग्रहणं तस्मिन् सूत्रे व्यर्थम्। अतः तद्व्यर्थं सत् किं ज्ञापयति? उत्तरपदाधिकारे प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति ज्ञापयति। किन्तु ततः प्राक् एवं विचारः, अयं लेखशब्दः अण्णन्तः अथवा घयन्तः, यतोहि घय प्रत्यय क्रियमाणेपि लेखशब्दः सिद्ध्यति, अणप्रत्यय क्रियमाणेपि लेखशब्दः सिद्ध्यति। तर्हि सूत्रे अणपदस्य उपादानात् अयं लेखशब्दः अण्णन्तः नास्ति, यतोहि अण्णन्तत्वेनैव तस्यापि ग्रहणात् अत्र अयं लेखशब्दः भावघयन्तः, अयं लेखशब्दः घयन्तः इति तत्र निर्णीयते। किन्तु तथा तत्र न उच्यते, भगवता भाष्यकारेण उच्यते अत्र लेखग्रहणम् अण्णान्तमेव। किमर्थम्? उत्तरपदाधिकारे प्रत्ययग्रहणे तदन्तग्रहणं नास्ति। नाम अन्येन उपायेन लेखशब्दस्य घयन्तत्वं साधितम्, अन्यथा तस्य अणः वैयर्थ्यापत्तिः। तर्हि तादृशयुक्त्या लेखपदस्य घयन्तत्वं साधयितुं न शक्यते। अतः तत्र
उत्तरपदाधिकारे प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति परिभाषा एव ज्ञापिता। लेखशब्दः अण्णन्तः एव, तस्मात् तस्याः परिभाषायाः स्वीकारे कुमारी ब्राह्मणीतरा इत्यत्र घरूप कल्प चेलड ब्रुव गोत्र मत हतेषु इत्यादि सूत्रेण तत्र कुमारी इत्यस्य पुंवद् भावः न भवति। ब्राह्मणीतरः इत्यत्र तरप्रत्यान्तत्वेन ब्राह्मणी इत्यत्र पुंवद् भावः भवति ब्राह्मणीतरः, किन्तु ब्राह्मणीतर उत्तरपदे तु कुमारी शब्दस्य पुंवद् भावः न भवति इति अत्र उक्तमस्ति। एवञ्च तदेव अत्र सर्वं टीकायाम् उपपादितमस्ति। संदेह निवृत्ते व्याख्यान अपेक्षत्वम् इति परिभाषा स्वारस्यकार्थं विहाय व्याख्यान अतिरिक्त निमित्त अनपेक्षत्वम् इति वक्रोक्तया प्रतिपादनन्तु यत्र व्याख्यानेन तद अतिरिक्त प्रमाणेन वा संदेहा निवृत्ति प्राप्ता तत्र व्याख्यानात् जायमान संदेह निवृत्तिरेव प्रकृत शास्त्र प्रवृत्ति प्रयोजकत्वम् इति बोधनाय। अतएव हृदयस्य इति सूत्रे लेखोच्चारण सामर्थ्यात् लेख इति घयन्ते तात्पर्यं प्राप्नोति, तथापि ज्ञापक परभाष्य व्याख्यानेन अण्णन्ता एव लेख पदस्य तात्पर्यम् अवधार्यते न तु घयन्ते। तथा च एतत् परिभाषा बलादेव यथोत्तरं मुनीनां प्रामाण्यम् इति वचनस्यापि सिद्धिः भवति। तदेव लिख्यते यथोत्तरं मुनीनां प्रामाण्यम् इति वचनमपि एतत् सिद्धार्थ अनुवादकम् एव न तु अपूर्वम्। वस्तुतस्तु नागेश भट्टेन इयं परिभाषा अथवा इदं वचनं धिन्विकृम्योरचा इति सूत्रे अकार विधानेन इदं वचनं ज्ञापितमस्ति। तथापि अत्र भूतिटीकाकारः कथयन्ति यथोत्तरं मुनीनां प्रामाण्यम् इति न अपूर्ववचनं, किन्तु एतत् परिभाषा सिद्धार्थ एतत् परिभाषया यः अर्थः सिद्धः तद् सिद्धार्थ अनुवादिका इयम् इति। तर्हि कः अर्थः एतस्य वचनस्य? तदा उच्यते पूर्व मुनीनाम् अभिप्रेते अर्थे यथोत्तरं पूर्व मुनीनां तात्पर्यम् एव उत्तरोत्तर मुनीनां न तु उत्तरोत्तर मुनीनाम् अभिप्रेते अर्थे पूर्व मुनीनाम् अभिप्रायः नास्ति इति तु परिभाषायाः अत्र अर्थः नास्ति। अन्यथा पूर्व मुनीनाम् अप्रामाण्यतापत्तिः एवं च पूर्व मुनीनामपि तात्पर्यम् उत्तरोत्तर मुनीनाम् अभिप्रेते अर्थे पूर्व मुनीनां तात्पर्यम् इति एतस्य वचनस्य अभिप्रायः। यत्तु शेखरकृतोक्तं धिन्विकृम्योरचा इत्याकारक विधानम् एतज् ज्ञापकं तन्न स्वस्य स्वप्रामाण्य साधकत्व अनौचित्यात्। यतो हि कश्चित् स्वीयस्य अप्रामाण्यं प्रतिपादयति वा, किन्तु नागेशः किं कथयति धिनोति इति रूप साधनार्थं धिन्विकृम्योरचा इत्यनेन तत्र वकारस्य स्थाने अकारम् आदेशं कृत्वा तस्य लोपः, अतः तस्य लोपस्य स्थानिवद्भावेन तत्र गुणः न भवति। किमर्थम् एवं कृतम् अस्ति? यतो हि अग्रे भगवान् भाष्यकारः वकारलोपः एव साक्षात् क्रियतां तस्य स्थाने वकारस्य आदेशं कृत्वा तत्र लोपः विधीयते, तत्र किमर्थं तथा गौरवम् अत्र आश्रियते? तदा उच्यते यदि साक्षात् वकारस्य लोपः अनेन सूत्रेण कृतः स्यात् तदानीं तु न धातु लोप आर्धधातुके इत्यनेन धात्व अवयव लोपे सति गुण वृद्धेः प्रतिषेधः स्यात्, तथापि वक्तुं शक्यते, किन्तु तथा न। अग्रे भगवान् भाष्यकारः तस्य सूत्रस्य प्रत्याख्यानं करोति। इदानीं प्रत्याख्यातेन सूत्रेण अत्र गुणस्य प्रतिषेधः कर्तुं न शक्यते।
अतः किम् आगतम् एतावता? भगवान् सूत्रकारः जानाति यद् अग्रे भगवान् भाष्यकारः मदीयस्य सूत्रस्य प्रत्याख्यानं विधास्यति, अतः अहम् अत्र सूत्रे अकारस्य विधानं करोमि इति सः चिन्तयति। अतः एतेन किम् आगच्छति? भगवान् पाणिनिः स्वविषये प्रामाण्यं प्रतिपादयति। एवं न भवति। तदेव टीकाकारः कथयति स्वस्य स्वाप्रामाण्य साधकत्व अनौचित्यात् तथा नागेशस्य मतम् अत्र न प्रामाण्यम् अर्हति। एतावदेव उच्यते। यतो हि नेट् अत्र समाप्तमस्ति। तर्हि अग्रे तेन अणुदित सवर्णस्य परिभाषा मूले किञ्चित् अवशिष्टमस्ति। तेन अणुदित सवर्णस्य इत्येतत् परिहाराय पूर्वेण अणग्रहणं परेण इणग्रहणम् इति लणसूत्रे भाष्ये स्पष्टम्। अणुदित सवर्णस्य च प्रत्यय इत्यस्मिन् सूत्रे अणप्रत्याहारः परेणैव इत्यत्र किं व्याख्यानं? कीदृशं तत्र व्याख्यानं कर्तव्यं? तर्हि उरत् इत्यस्मिन् सूत्रे तपरकरणम् एव बोधकं यत् अणुदित सवर्णस्य च प्रत्ययः इत्यस्मिन् सूत्रे अण प्रत्याहारः परेणैव। कथं तत्र ज्ञाप्यते, कथं तत्र व्याख्यानं क्रियते इति चेत् अचीकृतत्, अविवृधत्, अमीमृजत् इत्यादीनि णिजन्तानि लुङि रूपाणि सन्ति। अची कृत अत, इदानीं लुङ् लकारे द्वित्वे इत्यादिकं सर्वं कृते क्रीत संशब्दने धातु अस्ति। अची क्रीत अत, अस्याम् अवस्थायाम् उरत् इति सूत्रं प्रवर्तते। इदानीम् उरत् इति सूत्रेण चङ् परे क्री धातु घटकस्य दीर्घरीकारस्य स्थाने ह्रस्वहरिकारः विधीयते, अतः अचीकृतत् इति रूपं तत्र सिद्ध्यति। इदानीं पश्यन्तु किमर्थं तत्र तपरकरणं कृतमस्ति। यदि अणुदित सवर्णस्य च प्रत्यय इत्यस्मिन् सूत्रे अण इति प्रत्याहारः पूर्वेण णकारेण गृहीता स्यात् तदानीं ऋकारे सवर्णग्राहकता नास्ति। नाम पूर्वेण णकारेण गृह्यमाणे तु ऋकारः अणत्वात् सवर्णं न बोधयति, सवर्णं न उपस्थापयति। तस्मात् ऋकारः उरत् सूत्रे ऋकारः स्वसवर्णान् दीर्घान् न बोधयिष्यति। तस्मात् ह्रस्वः एव उद्देश्य भूते दीर्घे ऋकारे भविष्यति। कथं तत्र तपरकरणं कृतमस्ति? तदेव तपरकरणं व्यर्थं सज्ञापयति यद् अण प्रत्याहारः अस्मिन् सूत्रे परेण गृह्यते। तस्मात् यदा परेण प्रत्याहारः गृह्यते तदानीं तु अयं ऋकारः अणपदबोध्यः स्वसवर्णग्राहकः। तस्मात् तपरकरणाभावे ऋकारः स्थानीभूतस्य दीर्घरीकारस्य स्थाने दीर्घः एव जायेत, तन्माभूत। अतः तत्र तपरकरणं स्वांसे चारितार्थ्यं भवति। अत्र कश्चित् आक्षिपति, अयि भो भाव्यमानेन सवर्णानां ग्रहणं न भवति, अयं ऋकारः भाव्यमानः कथं स्वसवर्णान् ग्रहीष्यति इति चेत् सत्यं। भाव्यमानेन सवर्णानां ग्रहणं नास्ति, तस्मात् तत्र अयं ऋकारः भाव्यमानः विधीयमानत्वात् स्वसवर्णान् न गृह्णाति खलु इति चेत् सत्यं। तथापि उद्योते नागेश भट्टेन लिख्यते सा एव पङ्क्ति शब्दरत्नकारेण तत्र अस्य सूत्रस्य अणुदित सवर्णस्य च प्रत्यय इति सूत्रस्य शब्दरत्नेऽपि लिख्यते। यदि तत्र नाम भाव्यमानत्वं कुत्र अस्ति, विधेयत्वं किं भवति? भाव्यमानत्वं नाम किं, विधेयत्वं नाम किं? यत्र अपूर्वबोधकता भवति। यदि च तत्र सूत्रे स्वरूपान्तरनिवृत्त्यभावेन स्वरूपाभ्यनुज्ञानरूपार्थत्वेनैव तस्य ऋकारस्य अपूर्वबोधकत्वाभावात् अविधेयकत्वं, नाम तत्र का पंक्ति भवतु न स्मरामि, किन्तु तस्य अभिप्रायः तदेव। यदि तत्र तपरकरणं न स्यात् तदानीं तस्मिन् अपूर्वबोधकता एव न स्यात्। कथं न स्यात्? तदानीं सः ऋकारः आदेशान्तरनिवृत्त्यर्थ अभावकः, आदेशान्तरनिवृत्त्यकः न भवति, किञ्च स्वरूप अभ्यनुज्ञान अर्थतया केवलं स्वीयस्य स्वरूपस्य एव बोधनं करोति। तदानीं तस्मिन् अपूर्वबोधकत्व अभावात्
विधेयत्वम् एव नास्ति। विधेयत्वाभावाद् भाव्यमानेन सवर्णानां ग्रहणं न इति परिभाषायाः तत्र उपस्थितिरेव न भवति। तपर कृते तु उपस्थितिर्भवति इति विषयः अन्यः। नाम तपर कृते तु तत्र विधेयत्वम् अस्ति इति तु अन्या कथा, किन्तु तपरत्वाभावे तत्र ऋकारे अपूर्वबोधकत्वं नास्ति। तस्मात् तत्र विधेयमानत्व अभावात् परिभाषायाः तत्र अवसरः नास्ति। एवं च अणुदित सवर्णस्य च प्रत्यय इत्येतत् सूत्र परिहाय अन्यत्र सर्वत्र अण प्रत्याहारः पूर्वेणैव णकारेण इति सिद्धान्तः। इण प्रत्याहारस्तु परेणैव। तत्र किं प्रमाणं? व्याकरणशास्त्रे यत्र यत्र इण प्रत्याहारः स च इण प्रत्याहारः परेणैव। तत्र अचिष्णु धातु भ्रुवां इवोर्यङ्गु वङ्गौ इति सूत्रे इवो इत्येव प्रमाणं। यदि तस्मिन् सूत्रे यदि इण प्रत्याहारः पूर्वेण स्यात् तर्हि अचिष्णु धातु भ्रुवाम् इत्यस्मिन् सूत्रे युवो इत्यस्य स्थाने इणः इत्येव उच्येत भगवता भाष्यकारे भगवता सूत्रकारेण, किन्तु तथा नोक्तं। तथा कथ्यमाने कः भेदः आयाति? अर्धमात्रा लाघवं भवति। यतो हि युवो इति कथनेन तत्र सार्धत्रयमात्राः जायन्ते, इणः इति कथनेन मात्रात्रयाणामेव बोधः भवति। कथं? युवो इति कथनेन यकारस्य वकारस्य अर्धमात्राः, एवं च ओकारस्य मात्राद्वयं विसर्गस्य अर्धमात्रा आहत्य सार्धमात्रात्रयं भवति। इणा इति कथनेन इकारस्य एका मात्रा, णकारस्य अर्धमात्रा, अकारस्य एका मात्रा, विसर्गस्य अर्धमात्रा इति आहत्य मात्रात्रयं भवति। तर्हि मात्रा सार्धमात्रात्रयपेक्षया मात्रात्रयस्य लघुत्वात् तदेव वक्तुम् उचितं स्यात्, तथा न उक्तम्। अतः तद् बोधयति यत् इण प्रत्याहारः परेणैव न तु पूर्वेण इति उक्त्वा एतत् सर्वं गुरूणां चरणयोः समर्प्य अहं विरमामि। यथा मम मति तथैव अत्र उपस्थापितं, यथा गुरुभ्यः श्रुतं मया तथैव अत्र उपस्थापितम् इत्युक्त्वा अहं विरमामि। अत्र इयं व्याख्यानमाला अग्रेपि प्रचलिष्यति। श्वः तत्र गुरुकल्पानां रामसलाही द्विवेदी महाभागानाम् अत्र भूति पदार्थविमर्शः इति विषयम् अधिकृत्य व्याख्यानं भविष्यति। तत्र भवन्तः सर्वेपि परमगुरूणां राममनोहर मिश्र महाभागानां स्मृति व्याख्यानमालायाम् एतत् सर्वं श्रोतुं शक्ष्यन्ति इत्युक्त्वा अहं विरमामि। सर्वेभ्यो नमो नमः। गुरूणां चरणौ परमगुरूणां चरणौ नतदति समर्प्य विरमामि। नमो नमः।